श्रीयंत्रोद्धारक हनुमत्स्तोत्रम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं त्रिंशत्कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं त्रिंशत्कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण
पूजितं च विधानतः। त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं। यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 63कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं। यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 63कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं
लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं
पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमह्वै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमह्वै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं
संयुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं
हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं। यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं। यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं
कपीनां प्राणदातारं शीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं शीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं
स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं शीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतेः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं 32लक्षणोपेतं स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यमं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयकरं हस्तौ हृदिस्थौ सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जनं सर्वदाभीष्टदातारं शतां वै दृढमहवै अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं शीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमै धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतेः यः करोत्यत्र सन्देहं
स याति नरकं ध्रुवम्। यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसमुत्तमं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते।